अथ श्री रुद्रकवचम्। ॐ अस्य श्रीरुद्रकवचस्तोत्र महामन्त्रस्य दुर्वासा ऋषि अनुष्टुप् छन्दः त्र्यम्बकरुद्रो देवता रां बीजं श्रीं शक्तिः ह्रीं कीलकं मम मनसोऽभीष्टसिद्ध्यर्थे जपे विनियोगः। राविद्यादि षड्बीजैः षडङ्गन्यासः। दुर्वासा उवाच। प्रणम्य शिरसा देवं स्वयंभूपरमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवरं प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा। रुद्रो मे जाग्रतः पातु पातु पर्शवो हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः। नेत्रो त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयो पातु मे शम्भुः नासिकायां सदाशिवः। वागीशः पातु मे जिह्वाम् ओष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहो चैव पिनाकधृतः। हृदयं मे महादेव ईश्वरो व्यातः सनातनं नाभिं कटिं च वक्षश्च पातु सर्वं उमापतिः। बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिव स्वरं रक्षतु महेश्वरो गात्राणि च यथाक्रमं। वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधरा नित्यं रक्षतु त्रिदशेश्वरः। प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम्। शीतोष्णादथ कालेषु तु इन्द्रो मम कण्टके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वजा। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासामुनिकल्पितम्। समाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परम् आरोग्यं पुण्यमायुष्यवर्धनं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विद्यते क्वचित्। अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय। त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक। पाशं खट्वं दिव्य अस्त्रं त्रिशूलं रुद्रमेव च। नमस्कारोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने गमने चैव त्राहि मां भक्तवत्सल। त्वं चित्त्वामादिश्चैव त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा। सर्वज्वरभयं छिन्धि सर्वव्याधिनिवारणम् अस्य रुद्रलोकं स गच्छति रुद्रलोकं स गच्छतो नमः।